सः अध्यापकात् पठति। राहुलः विद्यालयं गच्छति। सः प्रातः गृहात् गच्छति। सः अध्यापकात् पठति। यदा अवकाशः भवति सः विद्यालयात् आगच्छति। पितामहः आपणात् फलानि आनयति। पितामहः आपणात् फलानि आनयति। अम्बा आपणाभ्यां फलानि आनयति। जनाः आपणेभ्यः वस्तूनि आनयन्ति। मातामही देवाय पुष्पहारं गुम्फन्ति। मातामही देवाय पुष्पहारं गुम्फति। सा उद्यानं गच्छति। सा उद्यानात् पुष्पाणि आनयति। राहुलः विद्यालयं गच्छति। सः प्रातः गृहात् गच्छति। सः अध्यापकात् पठति। यदा अवकाशः भवति सः विद्यालयात् आगच्छति। पितामहः आपणात् फलानि आनयति। अम्बा आपणाभ्यां फलानि आनयति। जनाः आपणेभ्यः वस्तूनि आनयन्ति। मातामही देवाय पुष्पहारं गुम्फति। सः उद्यानं गच्छति। सा उद्यानात् पुष्पाणि आनयति। जनकः प्रातः कार्यालयं गच्छति। सः सायं कार्यालयात् गृहम् आगच्छति। सः कार्यवशात् यदा कदा विदेशं गच्छति। अद्य सः वायुयानेन विदेशात् आगच्छति। अधुना सायंकालः। सूर्यः अस्तं गच्छति। कृषकः क्षेत्रेभ्यः गृहम् आगच्छन्ति। बालकाः अपि क्रीडाक्षेत्रात् आगच्छन्ति। बालकाः अपि क्रीडाक्षेत्रात् आगच्छन्ति। सूर्यात् प्रकाशः भवति। पुष्पेभ्यः सुगन्धः निर्गच्छति। परिश्रमात् विना कार्याणि न सिद्ध्यन्ति। परिश्रमेण सर्वः सफलः भवति। पश्य वानरः वृक्षात् अवतरति। वानरः कुतः अवतरति? सः वृक्षात् अवतरति। वानरौ वृक्षाभ्याम् अवतरतः पवनः वहति। तत्र पत्राणि पतन्ति। पत्राणि कुतः पतन्ति? पत्राणि वृक्षेभ्यः पतन्ति। शब्दार्थः गृहात् फ्रम् होम्। आपणात् फ्रम् द मार्केट। बीजात् फ्रम् द सीड। अवतरति कम डाउन। निर्गच्छति कम्स आउट। आनयति ब्रिंग्स। कुतः वेर फ्रम्। वृक्षात् फ्रम् ट्री। क्षेत्रेभ्यः फ्रम् द फील्ड। उद्यानात् फ्रम् द गार्डन। घुम्पन्ति स्ट्रिंग्स। उद्भवति कम्स आउट ग्रोन। सिद्ध्यन्ति accomplished।